नमः ॐ श्रीपरमात्मने श्री नमः अथ श्रीमद्भगवद्गीता अथ प्रथमोऽयः अर्जुनविषादयोगः द्रुतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मों व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरामहेश्वासाः भीमार्जुनसमायुधि युयूथा विराटश्च द्रुपदश्च महारदः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च सैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वमाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः सूराः मदर्थेत्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युक्तविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्रिदमेतेषां बलं भीमाभिरक्षितम्